अथ पंचदशोऽध्यायः। श्रीशुक उवाच। ऊचतुर्मृतकोपान्ते पतितं मृतकोपमं शोकाभिभूतं राजानं बोधयन्तौ सदुक्तिभिः। कोऽयं स्यात्तव राजेन्द्र भवान् यमनुशोचति। त्वं चास्य कतमः सृष्टौ पुरेदानीमतः परं। यथा प्रयान्ति संयान्ति स्रोतो वेगेन बालुकाः। संयुज्यन्ते वियुज्यन्ते तथा कालेन देहिनः। यथा धाना सुवैधाना भवन्ति न भवन्ति च। एवं भूतेषु भूतानि चोदितानि शमायया। वयं च त्वं च ये चेमे तुल्यकालाश्चराचराः। जन्म मृत्योर्यथा पश्चात् प्राङ्नैव मधुनापि भोः। भूतैर्भूतानि भूतेशः सृजत्यवति हन्त्यजः। आत्मसृष्टैरस्वतन्त्रैरनपेक्षोऽपि बालवत्। देहेन देहिनो राजन् देहाद्देहोऽभिजायते। बीजादेव यथा बीजं देह्यर्थ इव शाश्वतः। देहदेहि विभागोऽयमविवेककृतः पुरा। जातिव्यक्तिविभागोऽयं यथा वस्तुनि कल्पितः। श्रीशुक उवाच। एवमाश्वासितो राजा चित्रकेतुर्द्विजोक्तिभिः प्रमृज्य पाणिना वक्त्रमाधिम्लानमभाषत। राजोवाच। कौयुवां ज्ञानसम्पन्नौ महिष्ठौ च महीयसाम् अवधूतेन वेषेण गूढा विहसमागतौ। चरन्ति ह्यवनौ कामं ब्राह्मणा भगवत्प्रियाः। मादृशां ग्राम्यबुद्धीनां बोधायोन्मत्तलिङ्गिनः। कुमारो नारदरुभुरङ्गिरा देवलोसितः। अपान्तरतमो व्यासो मार्कण्डेयोऽथ गौतमः। वसिष्ठो भगवान् रामः कपिलो बादरायणिः। दुर्वासा याज्ञवल्क्यश्च जातुकर्ण्यस्तथारुणिः। रोमशश्च वनो दत्त आसुरिः स पतञ्जलिः। ऋषिर्वेदशिरा बोध्यो मुनिः पञ्चशिरास्तथा। हिरण्यनाभः कौसल्यः श्रुतदेवऋतध्वजः। एते परे च सिद्धेशाश्चरन्ति ज्ञानहेतवः। तस्माद्युवां ग्राम्यपशोर्मम मूढधियः प्रभु। अन्धे तमसि मग्नस्य ज्ञानदीप उदीर्यताम्। अङ्गिरा उवाच। अहं ते पुत्रकामस्य पुत्रदोऽस्म्यङ्गिरा नृप। एष ब्रह्मसुतः साक्षान्नारदो भगवान् ऋषिः। इत्थं त्वां पुत्रशोकेन मग्नं तमसि दुस्तरे। अतदर्हमनुस्मृत्य महापुरुषगोचरम् अनुग्रहाय भवतः प्राप्ता वावामिह प्रभो। ब्रह्मण्यो भगवद्भक्तो नावसीदितुमर्हति। तदैव ते परं ज्ञानं ददामि गृहमागतः। ज्ञात्वान्याभिनिवेशं ते पुत्रमेव ददावहम्। अधुना पुत्रिणां तापो भवतैवानुभूयते। एवं दारागृहारायो विविधैश्वर्यसम्पदः। शब्दादयश्च विषयाश्चलाराज्यविभूतयः। महीराज्यं बलं कोशो भृत्या मात्याः सुहृज्जनाः। सर्वेऽपि शूरसेने मे शोकमोहभयार्तिदाः। गन्धर्वनगरप्रख्याः स्वप्नमाया मनोरथाः। दृश्यमाना विनार्थेन न दृश्यन्ते मनोभवाः। कर्मभिर्ध्यायतो नानाकर्माणि मनसो भवन्। अयं हि देहिनो देहो द्रव्यज्ञानक्रियात्मकः। देहिनो विविधक्लेशसन्तापकृदुदाहृतः। तस्मात् स्वस्थेन मनसा विमृश्य गतिमात्मनः। द्वैते ध्रुवार्थविश्रम्भं त्यजोपशममाविश। नारद उवाच। एतां मन्त्रोपनिषदं प्रतीच्छ प्रयतो मम। यां धारयन् सप्तरात्रात् द्रष्टा सङ्कर्षणं प्रभुम्। यत्पादमूलमुपसृत्य नरेन्द्रपूर्वे शर्वादयो भ्रममिमं द्वितयं विसृज्य। सद्यस्तदीयमतुलानधिकं महित्वं प्रापुर्भवानपि परं न चिरादुपैति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुसान्त्वनं नाम 15 पंचदशोऽध्यायः।